वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। पूर्वतने सत्रे एतावत् उक्तमासीत् यक्षः मेघमुद्दिश्य वदति भवान् मम प्रियायाः गृहपर्यन्तं गच्छतु तां वदतु भर्तुर्मित्रं प्रियमविधवे तेन एव अहं प्रेषितः अस्मि इति वदतु इति उक्तवान् अस्ति। तदा तस्याः प्रतिस्पन्दः कीदृशः भविष्यति इति चेत् हनुमन्तं दृष्टवत्याः सीतायाः या अवस्था भवति तादृशी अवस्था तस्याः भविष्यति। अत्यन्तम् औत्सुक्येन भवन्तं सा पश्यति इति तत्र उक्तम् अस्ति। तदनन्तरं भवान् मम सन्देशं वदेत् इति इदानीं वदति। तामायुष्मन् मम च वचनात् आत्मनश्चोपकर्तुम् ब्रूयादेवं तव सहचरो रामगिर्याश्रमस्थः अव्यापन्नः कुशलमबले पृच्छति त्वां वियुक्तः पूर्वाभाष्यं सुलभविपदां प्राणिनाम् एतदेव इति श्लोकः। ताम् आयुष्मन् मम च वचनात् आत्मनः च उपकर्तुं ब्रूयात् एवं। वस्तुतः ब्रूया एवं इति भवेत्, अत्र न लक्षितं ब्रूयाः एवं इति। ब्रूया एवं तव सहचरः रामगिरि आश्रमस्थः अव्यापन्नः कुशलम् अबले पृच्छति त्वां वियुक्तः पूर्वाभाष्यं सुलभविपदां प्राणिनाम् एतदेव। सः वदन्नस्ति, हे मित्रा, तां नाम मम प्रियां यक्षीम् उद्दिश्य भवान् एवं वदेत्। त्वं ब्रूयाः ब्रूयाः एवं ब्रूया एवं। अत्र तु ब्रूयादेवम् इत्यस्ति। एवमस्ति चेदपि भवान् इति अद्याहारकरणेन एतदपि शुद्धं भवति, किन्तु ब्रूया एवं ताम् एवं ब्रूयाः। कथम् इति चेत् तत् किमर्थम् इति चेत् कारणद्वयेन। एकं तु मम वचनात्, अहम् उक्तवान् अस्मि इति कारणतः मम वचनात् एवं ब्रूयाः। अन्यदेकं वदति आत्मनः च उपकर्तुम्। आत्मनः उपकारं कर्तुमपि भवान् एवं वदतु। आत्मनः उपकारं कर्तुम् इत्युक्ते कथम् इति प्रश्नः भवति। व्याख्यानकारः लिखति, कोऽपि जनः परोपकारं करोति चेत् सः आत्मनि धन्यताम् अनुभवति। उपकारं कृतवान् इति सः धन्यताम् अनुभवति। एवं मम उपकारकरणेन भवान् अपि धन्यः भवति। तस्मात् कारणात् मम वचनात् तथैव आत्मनः उपकर्तुं च, आत्मनः उपकारं कर्तुं च भवान् मम वचनम् एवं ब्रूयात्, त्वं ब्रूयाः। तत्र संबोधनं कृतमस्ति आरम्भे एव आयुष्मन्। हे आयुष्मन् मेघ, तां नाम मम प्रियां यक्षीं मम वचनात् आत्मनः उपकर्तुं च एवं ब्रूयाः।
तर्हि कथं वक्तव्यम् इति चेत् तव सहचरः रामगिर्याश्रमस्थः। तव सहचरः कः? सोऽयं यक्षः अहं। तव सहचरः कुत्र अस्ति इति चेत् रामगिर्याश्रमेषु तिष्ठति। अतः सः अस्ति रामगिर्याश्रमस्थः। रामगिरि आश्रमेषु सः तिष्ठति। रामगिर्याश्रमेषु सः तिष्ठति। कथं तिष्ठति इति चेत् अव्यापन्नः। सः व्यापन्नः नास्ति। व्यापन्नः इत्यस्य अर्थः अस्ति मृतः इति। सः न मृतः, जीवति, अव्यापन्नः अस्ति। किन्तु सः कथम् अस्ति इति चेत् वियुक्तः अस्ति। त्वया वियुक्तः अस्ति, विरहपीडितः अस्ति, दूरे अस्ति। तादृशः सः भवत्याः प्रियकरः यक्षः अबले त्वां कुशलं पृच्छति। सः यक्षः त्वाम् उद्दिश्य कुशलं पृच्छति। यक्ष्याः संबोधनमस्ति अबले। हे अबले, त्वाम् उद्दिश्य सः यक्षः कुशलं पृच्छति। कुशलं वा? भवती कथमस्ति? सः कथमस्ति इति पृच्छति चेत् सः मृतः नास्ति, नाम जीवति। अत्यन्तं कष्टेन विरहावस्थायां सः जीवति। तादृशः सः भवतीं कुशलं पृच्छति। प्रथमवाक्यरूपेण कुशलवाक्यमेव सः पृच्छति, कुशलप्रश्नमेव पृच्छति। अनन्तरं वदति सः, सुलभविपदां प्राणिनाम् एतदेव पूर्वाभाष्यं खलु। ये च प्राणिनः सन्ति सुलभविपदः, येषां विपदः सुखेन लभ्यन्ते। कष्टम् अत्यन्तं सहजतया, एकस्यानन्तरम् एकं कष्टं, तथा कष्टानि विपदः सुखेन लभ्यन्ते। तादृशाः जनाः स्मः केचन। अहमपि तादृशः, भवती अपि तादृशी अस्ति। अतः वयं सर्वेपि सुलभविपदः प्राणिनः। सुलभविपदां प्राणिनां संभाषणादिषु प्रथमं पूर्वाभाष्यं, पूर्वं वक्तव्यम्। आरम्भेव यद्वक्तव्यं तत् किमिति चेत् एतदेव कुशलं खलु। कुशलवार्ता एव सर्वप्रथमं वक्तव्या खलु। अन्यद् यत्किञ्चित् वक्तव्यमस्ति तत्सर्वमपि अनन्तरं। प्रथम पीठिकारूपेण किं वक्तव्यमिति चेत् कुशलं वक्तव्यम्। अतः एतदेव नाम कुशलम् इत्येव सुलभविपदां प्राणिनां पूर्वाभाष्यम् अस्ति। तस्मात् कारणात् भवता एवमेव वक्तव्यम्। तर्हि अन्वयः, हे आयुष्मन् संबोधनं मम वचनात् आत्मनः उपकर्तुं च ताम् एवं ब्रूयाः, त्वं ब्रूयाः। किमिति चेत् तव सहचरः रामगिर्याश्रमस्थः अव्यापन्नः अस्ति, किन्तु वियुक्तः अस्ति। अव्यापन्नः वियुक्तः। तादृशः सः त्वां कुशलं पृच्छति। हे अबले इति एकं संबोधनं। हे अबले, सः त्वां कुशलं पृच्छति। अनन्तरं वदति, सुलभविपदां प्राणिनाम्, येषां निरन्तरं विपदः सुखेन प्राप्यन्ते, तादृशाः प्राणिनः। सुलभविपदां प्राणिनाम् एतदेव पूर्वाभाष्यं, नाम कुशलप्रश्नः, कुशलविषये पृच्छाकरणं यदस्ति एतदेव पूर्वाभाष्यम्, आरम्भे वक्तव्यम्। एतदेव खलु, तदर्थम् एवं भवान् वदतु इति अस्य श्लोकस्य अर्थः।
ततः अग्रिमः श्लोकः अस्ति, अहं कुशली अस्मि, भवती कथमस्ति इति कुशलवार्ता पृष्टा। अनन्तरं वदति सः, श्यामास्वङ्गं चकितहरिणी प्रेक्षणे दृष्टिपातं, वक्त्रच्छायां शशिनिशिखिनां बर्हबारेषु केशान्, उत्पश्यामि प्रतनुषु नदीवीचिषु भ्रूविलासान्, हन्तैकस्मिन् क्वचिदपि न ते चण्डी सादृश्यमस्ति। श्यामासु अंगम चकितहरिणी प्रेक्षणे दृष्टिपातं, वक्त्रच्छायां शशिनी शिखिनां बर्हबारेषु केशान्, उत्पश्यामि प्रतनुषु नदीवीचिषु भ्रूविलासान्, हन्त एकस्मिन् क्वचिदपि न ते चण्डी सादृश्यम् अस्ति। सः वदन्नस्ति, हे चण्डी इति संबोधनं कुर्वन्नस्ति। चण्ड शब्दस्य चण्डस्त्वत्यन्तकोपनः इति अमरकोशः। यस्य अत्यन्तं कोपः अस्ति सः चण्डः इति कथ्यते। स्त्रियां चण्डी, तस्यैव शब्दस्य संबोधनरूपमस्ति हे चण्डी, नाम कोपशीले। स्वभावेन एषा यक्षी किञ्चिदिव कोपशीला अस्ति। अतः वदन्नस्ति, हे चण्डी, भवती तु इदानीं मम पार्श्वे नास्ति, भवत्याः दर्शनं न शक्यं। तदर्थम् अहं किं करोमि इति चेत्, तत्र भवत्याः सादृश्यं यत्र यत्र दृश्यते तद अन्विष्य अहं पश्यामि, उत्पश्यामि। नाम सुखेन द्रष्टुं न शक्यते, अहम् उत्प्रेक्षां कृत्वा पश्यन् अस्मि। ओ अत्र एतत् सादृश्यमस्ति, अत्र एतत् सादृश्यमस्ति इति अहं पश्यन् अस्मि। कुत्र तव सादृश्यं पश्यामि इति चेत्, श्यामासु अंगम्। श्यामा शब्दस्य प्रियंगुलता इति एका लता, लता विशेषः इति अर्थः। श्यामा लता या अस्ति, तां लतां यदा पश्यामि, अहो मम प्रिया अपि एतादृशी एव, तस्याः अंगम् एतादृशमेव इति तव अंगस्य सादृश्यम् अहं श्यामासु प्रियंगुलतासु उत्पश्यामि। श्यामासु अंगम् उत्पश्यामि। तथैव चकितहरिणी प्रेक्षणे दृष्टिपातम्। रामगिरौ तिष्ठति सः, तत्र कदाचित् हरिणाः भ्रमन्ति। तत्र या चकितहरिणी अस्ति, भीता या मृगी हरिणी अस्ति, तस्याः प्रेक्षणे, प्रेक्षणं दृष्टिं यदा पश्यामि, तत्र अहं भवत्याः दृष्टिपातम् उत्पश्यामि। भवत्याः दृष्टिपातः कथं भवति इति चेत्, भीतायाः हरिण्याः नेत्रयोः सादृश्यं तत्र भवति। अतः अहं चकितहरिणी प्रेक्षणे तव दृष्टिपातम् उत्पश्यामि। तथैव शशिनी वक्त्रच्छाया, आकाशं पश्यामि तदा तत्र चन्द्रः दृश्यते। तस्मिन् चन्द्रे शशिनी तव वक्त्रच्छाया, अत्रापि छाया शब्दस्य कान्तिः इत्यर्थः। अतः तव मुखस्य छायाम् अहं शशिनी उत्पश्यामि, चन्द्रे उत्पश्यामि। चन्द्रं यदा पश्यामि, अहो मम प्रियायाः मुखस्य सादृश्यम् अत्र अस्ति इति उत्प्रेक्षां कृत्वा पश्यामि। तथैव शिखिनां बर्हभारेषु केशान्। अरण्यं, तत्र बहवः मयूराः भवन्ति। तेषां मयूराणां शिखिनां बर्हभारः, कलापः यः अस्ति, कलापसमूहः,
बर्हभारेषु अहं केशान् उत्पश्यामि। ओ मम प्रियायाः केशाः अपि एतादृशाः दीर्घाः सन्ति, सुन्दराः सन्ति इति तान् अहं तत्र उत्पश्यामि। एवम् एतेषु बर्हभारेषु केशान् उत्पश्यामि। तथैव नदीवीचिषु, नद्याः वीचिषु, नद्याः प्रवाहेषु, तरङ्गेषु, तत्रापि कीदृशेषु इति चेत् प्रतनुषु नदीवीचिषु, कृशतां गतेषु नद्याः तरङ्गेषु। महान् जलप्रवाहः भवति तदा न, कृशतां गतेषु नदी तरङ्गेषु अहं तव भ्रूविलासान् उत्पश्यामि। कदाचित् कोपः भवति, तदा भवत्याः भ्रूविलासः कीदृशः भवति इति अहं जानामि। इदानीं तान् भ्रूविलासान्, भ्रूभङ्गान् कुत्र उत्पश्यामि इति चेत् प्रतनुषु नदीवीचिषु, प्रतनुषु कृशतां गतेषु नदीवीचिषु, नदी तरङ्गेषु तव भ्रूविलासान् अहम् उत्पश्यामि। अन्ते वदति तव सादृश्यं सर्वमपि एकत्रैव मूर्तीभूतं सर्वथा न दृश्यते एव। अतः सा वदन् अस्ति, हे चण्डी, क्वचिदपि एकस्मिन् तव सादृश्यं न अस्ति। कुत्रापि एकस्मिन् वस्तुनि, एकं वस्तु अथवा एकः जनः पूर्णतया भवत्याः सदृशः दृश्यते इति नास्ति एव। अतः सादृश्यं, तव सादृश्यं मया द्रष्टव्यमस्ति चेत् एकैकं सादृश्यं एकस्मिन् वस्तुनि मया द्रष्टव्यमस्ति। अतः सा अन्ते वदति, हन्त, हे चण्डी, क्वचिदपि एकस्मिन् वस्तुनि तव सादृश्यं न अस्ति, नास्ति एव। सर्वान् मेलयित्वा कथमपि भवत्याः सादृश्यं अहं कष्टेन उत्पश्यामि, एकत्र तु नास्ति एव। तर्हि अन्वयः, हे चण्डी संबोधनं, श्यामासु अंगम, चकितहरिणी प्रेक्षणे दृष्टिपातं, शशिनी वक्त्रच्छायां, शिखिनां बर्हभारेषु केशान्, प्रतनुषु नदीवीचिषु भ्रूविलासान् अहम् उत्पश्यामि। हन्त, क्वचिदपि एकस्मिन् ते सादृश्यं न अस्ति। एवं अन्वयः। ततः अग्रिमः श्लोकः अस्ति, त्वामालिख्य प्रणयकुपितां धातुरागैः शिलायाम्, आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम्, अस्रैस्तावन्मुहुरुपचितैः दृष्टिरालुप्यते मे, क्रूरस्तस्मिन्नपि न सहते संगमं नौ कृतान्तः। त्वाम् आलिख्य प्रणयकुपितां धातुरागैः शिलायाम्, आत्मानं ते चरणपतितं यावत् इच्छामि कर्तुम्, अस्रैः तावत् मुहुरुपचितैः दृष्टिः आलुप्यते मे, क्रूरः तस्मिन् अपि न सहते संगमं नौ कृतान्तः इति पदविभागः। तर्हि पूर्वतनश्लोके उक्तमस्ति, कुत्रापि एकस्मिन् वस्तुनि भवत्याः सादृश्यं तु न दृश्यते एव। तर्हि कथं भवतीं पश्यामि? तदर्थं किं करोमि इति चेत् शिलायां भवत्याः चित्रम् अहं लिखामि। यक्षः सुन्दरः चित्रकारः अस्ति, चित्रं लेखितुं शक्नोति सः। तदर्थं सः चित्रं लिखति, वदति सः, त्वाम् आलिख्य, कीदृशीं त्वाम् इति चेत् प्रणयकुपितां,
पूर्वतनश्लोके उक्तमस्ति सा चण्डी अस्ति, कोपशीला अस्ति। प्रणयकुपितायाः तव चित्रम् अहं लिखामि। त्वामालिख्य प्रणयकुपितां। कुत्र लेखनम् इति चेत् शिलायाम्। अरण्ये काचित् विशाला शिला अस्ति, तस्यां शिलायां धातुरागैः, गैरिकम् इति कथ्यते, धातवः लभ्यन्ते, धातूनां रागः वर्णाः, ते एव वर्णाः। धातुरागैः शिलायां प्रणयकुपितां त्वां कथमपि लिखामि। एवमेकं सुन्दरं चित्रं लिखितवान्। प्रियायाः यक्ष्याः एकं सुन्दरं चित्रं लिखितवान् अस्ति। कीदृशं चित्रम् इति चेत् सा प्रणयकुपिता अस्ति। तर्हि कुपितायाः सान्त्वनं करणीयं। कथं सान्त्वनं करणीयम् इति चेत् तदर्थं सः आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम्। तस्मिन् चित्रे सः स्वस्यापि चित्रं लेखितुम् इच्छति। स्वस्य चित्रं कीदृशम् इति चेत् चरणपतितस्य स्वस्य चित्रम्। इत्युक्ते तस्याः कोपस्य प्रसादनं कर्तुम् एषः यक्षः किं कुर्वन् अस्ति इति चेत् तस्याः चरणयोः पातं कुर्वन् अस्ति, नमस्कारं कुर्वन् अस्ति। तादृशं स्वस्य चित्रम्। अत्र व्याख्यानं प्रकारद्वयेन अस्ति। प्रथमः प्रकारः एषः। इत्युक्ते स्वस्यापि पूर्णं चित्रं, यच्च चित्रं तस्याः पादयोः नमस्कारं करोति, तादृशं चित्रं लेखितुम् इच्छन्। द्वितीयं, तादृशः न अहं स्वयं तस्य चित्रस्य पादौ गृह्णामि। तादृशः यदा कर्तुम् इच्छामि, आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम्। आत्मानं तव चरणपतितं कर्तुम् इच्छामि। प्रकारद्वयेन यथा कथमपि गृह्यताम्। कथमपि भवत्याः चरणपतितम् आत्मानं कर्तुम् इच्छामि। तदर्थम् अहं यदा किञ्चिदिव नमनं करोमि, तदा मम मुहुरुपचितैः अश्रैः, अस्रं नाम अश्रु, कीदृशैः अश्रुभिः इति चेत् मुहुरुपचितैः, पुनः पुनः वर्धमानैः, प्रवृद्धैः, उपचितैः अश्रैः मम दृष्टिः आलुप्यते। दृष्टिरेव लुप्ता भवति। नेत्रयोर्मध्ये पूर्णतया जलं यदा भवति, पुरतः किमस्ति तद् द्रष्टुमेव न शक्नोति। अतः अहं भवत्याः पादौ कुत्र स्तः इति अन्विष्य नमस्कारं कर्तुं यद्यपि इच्छामि, किन्तु मुहुरुपचितैः अश्रैः प्रवृद्धैः अश्रुभिः मम दृष्टिः आलुप्यते, नष्टा भवति। अन्ते सा वदति अतएव हन्ता तस्मिन्नपि नौ संगमं कृतान्तः न सहते। किमर्थम् एवं भवति इति चेत् तस्याम् अवस्थायामपि त्वं चित्रगता असि, अहमपि चित्रगतः अस्मि, अथवा त्वं चित्रगता असि, अहं तु जीवन् अस्मि। एतादृशयोः आवयोरपि संगमं कृतान्तः नाम यमः, अत्र दैवम् इत्यर्थः। दैवं न सहते एव। अतः तथा नमस्कारं कर्तुं सः अवसरमेव न ददाति। तस्मात् कारणात् आवयोः संगमः तत्रापि न भवति एव। अतः कृतान्तः तस्मिन्नपि आवयोः संगमं न सहते। अन्वयः तर्हि शिलायां धातुरागैः प्रणयकुपितां त्वाम् आलिख्य आत्मानं ते चरणपतितं यावत् कर्तुम् इच्छामि, तावत् मुहुः उपचितैः अश्रैः मे दृष्टिः आलुप्यते। क्रूरः कृतान्तः तस्मिन्नपि
नौ नाम आवयोः संगमं न सहते। शृंगाररसे विप्रलम्भ शृंगारः इत्यस्ति। द्वौपि दूरे दूरे यदा भवतः तदा तस्य वर्णनं पूर्णतः अस्मिन् काव्ये तदेव अस्ति। विशेषतया विप्रलम्भ शृंगार प्रधानः अस्ति एषः काव्यविशेषः। अग्रिमः श्लोकः। संक्षिप्येत क्षण इव कथं दीर्घयामा त्रियामा सर्वास्वस्थास्वहरपि कथं मन्दमन्दातपं स्यात्। इत्थं चेतश्चटुलनयने दुर्लभ प्रार्थनं मे गाढोष्माभिः कृतमशरणं त्वद्वियोगव्यथाभिः। संक्षिप्येत क्षणः इव कथं दीर्घयामा त्रियामा सर्वावस्थासु अहः अपि कथं मंदमंदातपं स्यात्। इत्थं चेतः चटुलनयने दुर्लभ प्रार्थनं मे गाढोष्माभिः कृतं अशरणं त्वद्वियोग व्यथाभिः इति पदविभागः। यक्षः वदन्नस्ति इदानीं मम रात्रिः कथं जाता अस्ति इति चेत् अत्यन्तं दीर्घा जाता अस्ति। एकस्याः रात्र्याः यापनम् इत्युक्ते एकस्य वर्षस्य यापनमेव भवति। वर्षत्यम्बुदमालेयं वर्षत्येषा च शर्वरी। कुवलयानन्दे एकम् उदाहरणं दृश्यते। एषा अम्बुदमाला मेघमाला किं करोति इति चेत् वर्षति, जलं ददाति। अन्यद् वाक्यमस्ति वर्षत्येषा च शर्वरी। एषा शर्वरी नाम रात्रिः वर्षति नाम वर्षम् इव आचरति। एकस्याः रात्र्याः यापनं वर्षस्य यापनमेव भवति। अतः मम या रात्रिः अस्ति सा रात्रिः अस्ति दीर्घयामा त्रियामा। त्रियामा क्षणदाक्षपा। त्रियामा नाम रात्रिः इत्यर्थः। एषा रात्रिः कथमस्ति इति चेत् दीर्घयामा। दीर्घाः यामाः यस्याः सा त्रियामा इत्युक्ते रात्रेः यामत्रयमस्ति, त्रियामा अस्ति। किन्तु एकैकः यामः अपि अत्यन्तं दीर्घः भवति। तादृशी दीर्घयामा त्रियामा या अस्ति, दीर्घा रात्रिः या अस्ति सा क्षणः इव संक्षिप्येत किम्? एक लघु क्षणः इव ह्रस्वः भवेत् किम् इति अहं चिन्तयामि। यदा अत्यन्तं कष्टं भवति, समययापनं क्लेशाय भवति, तदा वयं चिन्तयामः तादृशी एका निद्रा आगच्छेत्, नेत्रोद्घाटन समये एषः समय अतीतः भवेत् रात्रिः, तथा चिन्तयामः, किन्तु तथा न भवति। कथं चिन्तयति इति चेत् दीर्घयामा त्रियामा क्षणः इव कथं संक्षिप्येत इति एक अभिलाषा एतस्य। पुनः अस्ति सर्वावस्थासु अहः अपि कथं मन्दमन्दातपं स्यात्। अहः नाम दिनं। दिनं कीदृशमस्ति इति चेत् वस्तुतः उग्रातपं दिनं। दिने सर्वत्रापि सूर्यस्य उग्रः आतपः भवति। दिनस्य सर्वासु अवस्थासु नाम सर्वेषु अपि कालेषु उग्रातपः भवति। अतः सर्वासु अपि अवस्थासु अहः अपि, अहः नाम दिनं, दिनमपि मन्दमन्दातपं यथा स्यात्, कथं स्यात् इति मम मनः दुर्लभ प्रार्थनम् अस्ति। यत् दुःखेन प्राप्तुं शक्यते, प्रायः प्राप्तुं न शक्यते एव,
तादृशीं प्रार्थनां मम मनः करोति। कां प्रार्थनां करोति? दीर्घयामा त्रियामा क्षणः इव यापितः भवेत् इति, यापिता भवेत् इति। तथैव सर्वासुपि अवस्थासु मन्दमन्दातपं यदस्ति अहः तद् मन्दमन्दातपं स्यात्, नाम अल्पातपमेव यथा स्यात् तथा मम मनः दुर्लभां प्रार्थनां करोति। एतादृशं दुर्लभ प्रार्थनं मे चेतः, मम चेतः मनः यदस्ति तत् गाढोष्माभिः त्वद्वियोगव्यथाभिः अशरणं कृतम् अस्ति। तव इदानीं वियोगस्य व्यथाः सन्ति, त्वद्वियोगव्यथाः। ताः व्यथाः कथं सन्ति इति चेत् गाढोष्माणः, गाढोष्माणाः इति मन्ये। अत्यन्तम् औष्ण्यम् अस्ति, तादृश नाम अत्यन्तम् असह्य वेदना सहिताः सन्ति त्वद्वियोग व्यथाः। तादृशीभिः व्यथाभिः मदीयं चेतः यदस्ति तत् अशरणं कृतम् अस्ति। मम शरणमेव नास्ति, गतिरेव नास्ति, सोढव्यमेव। तादृशी स्थितिः इदानीं मम आगता अस्ति। तर्हि अन्वयः दीर्घयामा त्रियामा कथं क्षणः इव संक्षिप्येत। सर्वासु अपि अवस्थासु अहः अपि मन्दमन्दातपं यथा स्यात्, नाम उग्रातपं यथा न स्यात्, मन्दमन्दातपं यथा स्यात् इत्थं मे दुर्लभ प्रार्थनं चेतः। दुर्लभा प्रार्थना यस्य तत् चेतः, दुर्लभ प्रार्थनं मे चेतः त्वद्वियोग व्यथाभिः गाढोष्माभिः त्वद्वियोग व्यथाभिः अशरणं कृतम् अस्ति। अत्र एकं संबोधनमस्ति, चेतश्चटुल नयने, चटुल नयने, चंचल नयने यक्षीमुद्दिश्य एतत् संबोधनमस्ति। ये चटुल नयने गाढोष्माभिः त्वद्वियोग व्यथाभिः मम चेतः इत्थम् अशरणं कृतम् अस्ति। तत्र कर्तृपदं किमिति चेत् त्वद्वियोग व्यथाः एव कर्तृपदं। तैः ताभिः त्वद्वियोग व्यथाभिः मदीयं चेतः अशरणं कृतम् अस्ति। अस्य श्लोकस्य तात्पर्यम् अत्र समापयामः।